ॐ श्री गणेशाय नमः। श्री हनुमद्रक्षास्तोत्रम्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः। आञ्जनेयो दृशौ पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः। जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः। करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजाः नाभिं सागरलङ्घनः। रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित्। ऊरुपुच्छबलः पातु भीमगर्वापहारकः। जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्षां यः सुकृते पठेत् सदीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छ सुवर्णवर्णं भजे ज्वलतकुण्डलमाञ्जनेयं। पद्मरागमणिकुण्डलत्विषां पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम्। उद्यदादित्यसङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजं। वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्यद्वीक्षणकोदण्ड हनुमन्तं विचिन्तयेत्। स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजे। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः। आञ्जनेयो दृशौ पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः। जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः। करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजाः नाभिं सागरलङ्घनः। रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित्। ऊरुपुच्छबलः पातु भीमगर्वापहारकः। जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्षां यः सुकृते पठेत् सदीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छ सुवर्णवर्णं भजे ज्वलतकुण्डलमाञ्जनेयं। पद्मरागमणिकुण्डलत्विषां पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम्। उद्यदादित्यसङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजं। वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्यद्वीक्षणकोदण्ड हनुमन्तं विचिन्तयेत्। स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजे। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः। आञ्जनेयो दृशौ पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः। जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः। करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजाः नाभिं सागरलङ्घनः। रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित्। ऊरुपुच्छबलः पातु भीमगर्वापहारकः। जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्षां यः सुकृते पठेत् स दीर्घायुः सुखी पुत्री बलवान् बुद्धिमान् भवेत्। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छ सुवर्णवर्णं भजे ज्वलतकुण्डलमाञ्जनेयं। पद्मरागमणिकुण्डलत्विषां पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम्। उद्यदादित्यसङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजं। वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्यद्वीक्षणकोदण्ड हनुमन्तं विचिन्तयेत्। स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजे। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः। आञ्जनेयो दृशौ पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः। जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः। करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजाः नाभिं सागरलङ्घनः। रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित्। ऊरुपुच्छबलः पातु भीमगर्वापहारकः। जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्ताश्च सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्षां यः सुकृते पठेत् सदीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छ सुवर्णवर्णं भजे ज्वलतकुण्डलमाञ्जनेयं। पद्मरागमणिकुण्डलत्विषां पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम्। उद्यदादित्यसङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजं। वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्यद्वीक्षणकोदण्ड हनुमन्तं विचिन्तयेत्। स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजे। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः। आञ्जनेयो दृशौ पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः। जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः। करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजाः नाभिं सागरलङ्घनः। रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित्। ऊरुपुच्छबलः पातु भीमगर्वापहारकः। जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्ताश्च सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्षां यः सुकृते पठेत् सदीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छ सुवर्णवर्णं भजे ज्वलतकुण्डलमाञ्जनेयं। पद्मरागमणिकुण्डलत्विषां पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम्। उद्यदादित्यसङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजं। वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्यद्वीक्षणकोदण्ड हनुमन्तं विचिन्तयेत्। स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजे। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः। आञ्जनेयो दृशौ पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः। जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः। करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजाः नाभिं सागरलङ्घनः। रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित्। ऊरू पुच्छबलः पातु भीमगर्वापहारकः। जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्षां यः सुकृते पठेत्। सदीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छ सुवर्णवर्णं भजे ज्वलतकुण्डलमाञ्जनेयं। पद्मरागमणिकुण्डलत्विषां पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम्। उद्यदादित्यसङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजं। वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्यद्वीक्षणकोदण्ड हनुमन्तं विचिन्तयेत्। स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजे। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः। आञ्जनेयो दृशौ पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः। जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः। करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजाः नाभिं सागरलङ्घनः। रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित्। ऊरू पुच्छबलः पातु भीमगर्वापहारकः। जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्षां यः सुकृते पठेत्। सदीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छ सुवर्णवर्णं भजे ज्वलतकुण्डलमाञ्जनेयं। पद्मरागमणिकुण्डलत्विषां पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम्। उद्यदादित्यसङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं। सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजं। वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्यद्वीक्षणकोदण्ड हनुमन्तं विचिन्तयेत्। स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजे। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशौ पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजाः नाभिं सागरलङ्घनः रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित्। ऊरुपुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्षां यः सुकृते पठेत् सदीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। वामे करे वैरिभिदं वहन्तं शैलं परे शङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलतकुण्डलमाञ्जनेयं। पद्मरागमणिकुण्डलत्विषां पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम्। उद्यदादित्यसङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजं। वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्यद्वीक्षणकोदण्ड हनुमन्तं विचिन्तयेत्। स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजे। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशौ पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजाः नाभिं सागरलङ्घनः रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित्। ऊरुपुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्षां यः सुकृते पठेत् सदीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। वामे करे वैरिभिदं वहन्तं शैलं परे शङ्खलहारटङ्कं ददानमच्छाच्छ सुवर्णवर्णं भजे ज्वलतकुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषां पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम्। उद्यदादित्यसङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजं। वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्यद्वीक्षणकोदण्ड हनुमन्तं विचिन्तयेत्। स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजे। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशौ पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजाः नाभिं सागरलङ्घनः रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित्। ऊरुपुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्षां यः सुकृते पठेत् सदीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। वामे करे वैरिभिदं वहन्तं शैलं परे शङ्खलहारटङ्कं ददानमच्छाच्छ सुवर्णवर्णं भजे ज्वलतकुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषां पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम्। उद्यदादित्यसङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजं। वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्यद्वीक्षणकोदण्ड हनुमन्तं विचिन्तयेत्। स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजे। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशौ पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु। कण्ठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः। करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजाः नाभिं सागरलङ्घनः। रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित्। ऊरू पुच्छबलः पातु भीमगर्वापहारकः। जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्षां यः सुकृते पठेत्। सदीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छ सुवर्णवर्णं भजे ज्वलतकुण्डलमाञ्जनेयं। पद्मरागमणिकुण्डलत्विषां पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम्। उद्यदादित्यसङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजं। वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्यद्वीक्षणकोदण्ड हनुमन्तं विचिन्तयेत्। स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजे। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः। आञ्जनेयो दृशौ पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः। जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः। करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजाः नाभिं सागरलङ्घनः। रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित्। ऊरू पुच्छबलः पातु भीमगर्वापहारकः। जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्षां यः सुकृते पठेत्। सदीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छ सुवर्णवर्णं भजे ज्वलतकुण्डलमाञ्जनेयं। पद्मरागमणिकुण्डलत्विषां पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम्। उद्यदादित्यसङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजं। वामहस्ते महाकृच्छ दशास्य करमर्दनम्। उद्यद्वीक्षणकोदण्ड हनुमन्तं विचिन्तयेत्। स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजे। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशौ पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजाः नाभिं सागरलङ्घनः रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित्। ऊरुपुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्ताश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्षां यः सुकृते पठेत् सदीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। वामे करे वैरिभिदं वहन्तं शैलं परे शङ्खलहारटङ्कं ददानमच्छाच्छ सुवर्णवर्णं भजे ज्वलतकुण्डलमाञ्जनेयं। पद्मरागमणिकुण्डलत्विषां पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम्। उद्यदादित्यसङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजं। वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्यद्वीक्षणकोदण्ड हनुमन्तं विचिन्तयेत्। स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजे। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशौ पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजाः नाभिं सागरलङ्घनः रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित्। ऊरुपुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्ताश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्षां यः सुकृते पठेत् सदीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। वामे करे वैरिभिदं वहन्तं शैलं परे शङ्खलहारटङ्कं ददानमच्छाच्छ सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषां पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम्। उद्यदादित्यसङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजं। वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्यद्वीक्षणकोदण्ड हनुमन्तं विचिन्तयेत्। स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजे। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशौ पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजाः नाभिं सागरलङ्घनः रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित्। ऊरुपुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्षां यः सुकृते पठेत् स दीर्घायुः सुखी पुत्रीं बलवान् बुद्धिमान् भवेत्। वामे करे वैरिभिदं वहन्तं शैलं परे शङ्खलहारटङ्कं ददानमच्छाच्छ सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषां पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम्। उद्यदादित्यसङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजं। वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्यद्वीक्षणकोदण्ड हनुमन्तं विचिन्तयेत्। स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजे। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशौ पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजाः नाभिं सागरलङ्घनः रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित्। ऊरुपुच्छबलः पातु भीमगर्वापहारकः। जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्ताश्च सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्षां यः सुकृते पठेत् सदीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छ सुवर्णवर्णं भजे ज्वलतकुण्डलमाञ्जनेयं। पद्मरागमणिकुण्डलत्विषां पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम्। उद्यदादित्यसङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजं। वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्यद्वीक्षणकोदण्ड हनुमन्तं विचिन्तयेत्। स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजे। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः। आञ्जनेयो दृशौ पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः। जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः। करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजाः नाभिं सागरलङ्घनः। रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित्। ऊरुपुच्छबलः पातु भीमगर्वापहारकः। जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्ताश्च सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्षां यः सुकृते पठेत् सदीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छ सुवर्णवर्णं भजे ज्वलतकुण्डलमाञ्जनेयं। पद्मरागमणिकुण्डलत्विषां पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम्। उद्यदादित्यसङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजं। वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्यद्वीक्षणकोदण्ड हनुमन्तं विचिन्तयेत्। स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजे। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा। रक्ष्यामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः। आञ्जनेयो दृशौ पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः। जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः। करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजाः नाभिं सागरलङ्घनः। रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित्। ऊरुपुच्छबलः पातु भीमगर्वापहारकः। जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्ताश्च सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्षां यः सुकृते पठेत् सदीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छ सुवर्णवर्णं भजे ज्वलतकुण्डलमाञ्जनेयं। पद्मरागमणिकुण्डलत्विषां पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम्। उद्यदादित्यसङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजं। वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्यद्वीक्षणकोदण्ड हनुमन्तं विचिन्तयेत्। स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजे। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः। आञ्जनेयो दृशौ पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः। जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः। करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजाः नाभिं सागरलङ्घनः। रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित्। ऊरुपुच्छबलः पातु भीमगर्वापहारकः। जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्ताश्च सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्षां यः सुकृते पठेत् सदीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छ सुवर्णवर्णं भजे ज्वलतकुण्डलमाञ्जनेयं। पद्मरागमणिकुण्डलत्विषां पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम्। उद्यदादित्यसङ्काश। मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजं। वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्यद्वीक्षणकोदण्ड हनुमन्तं विचिन्तयेत्। स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजे। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशौ पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजाः नाभिं सागरलङ्घनः रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित्। ऊरुपुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्षां यः सुकृते पठेत् सदीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छ सुवर्णवर्णं भजे ज्वलतकुण्डलमाञ्जनेयं। पद्मरागमणिकुण्डलत्विषां पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम्। उद्यदादित्यसङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजं। वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्यद्वीक्षणकोदण्ड हनुमन्तं विचिन्तयेत्। स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजे। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामि मां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशौ पातु रामचन्द्रप्रियश्रुति। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजाः नाभिं सागरलङ्घनः रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित्। ऊरुपुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीप्रदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्षां यः सुकृते पठेत् सदीर्घायु सुखी पुत्री बलवान् बुद्धिमान् भवेत्। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छ सुवर्णवर्णं भजे ज्वलतकुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषां पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम्। उद्यदादित्यसङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजं। वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्यद्वीक्षणकोदण्ड हनुमन्तं विचिन्तयेत्। स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजे।